रमो रमो सिद्ध साहुडम। यह श्री अरहत भक्ति है जिसके रचयिता हैं आचार्य श्री पूज्यपाद स्वामी। निसंगोहं जिनानां सदनमनुपमं त्रिपरितीत्य भक्त्या स्थित्वा गत्वा निजदोच्चरण परिणोऽन्तः शनैर्हस्तयुग्मं भाले संस्थाप्य बुद्ध्या मम दुरितहरं कीर्तये शक्रवन्द्यं निन्दादूरं सदाप्तं क्षयरहितममुं ज्ञानभानुं जिनेन्द्रं। श्रीमत्पवित्रमकलङ्कमनन्तकल्पं स्वयंभुवं सकलमङ्गलमादितीर्थं नित्योत्सवं मणिमयं निलयं जिनानां त्रैलोक्यभूषणमहं शरणं प्रपद्ये। श्रीमत्परं गम्भीर स्याद्वादमोघलाञ्छनं जीयात्त्रैलोक्यनाथस्य शासनं जिनशासनं। श्रीमुखालोकनादेव श्रीमुखालोकनं भवेत आलोकविहीनस्य तत्सुखावाप्तयः कुतः। अद्याभवत्सफलतानयनद्वयस्य देव त्वदीयचरणाम्बुजभीक्षणेन अद्य त्रिलोकतिलका प्रतिभासिते मे संसारवारिधिरयं चुलुकप्रमाणा। अद्य मे क्षालितं गात्रं नेत्रे च विमलीकृते स्नातोऽहं धर्मतीर्थेषु जिनेन्द्र तव दर्शनात्। नमो नमः सत्हितङ्कराय वीराय भव्याम्भुजभास्कराय अनन्तलोकाय सुरार्चिताय देवादिदेवाय नमो जिनाय। नमो जिनाय त्रिदशार्चिताय विनष्टदोषाय गुणार्णवाय विमुक्तिमार्गप्रतिबोधनाय देवादिदेवाय नमो जिनाय। देवाधिदेव परमेश्वर वीतराग सर्वज्ञ तीर्थकर सिद्ध महानुभाव त्रैलोक्यनाथ जिन पुंगव वर्धमान स्वामिन् गतोऽस्मि शरणं चरणद्वयन्ते। जितमदहर्षद्वेषा जितमोहपरिशः जितकषायः जितजन्ममरणरोगा जितमात्सर्या जयन्तु जिनाः। जयतु जिनवर्धमानस्त्रिभुवन हितधर्मचक्रनीरज बन्धु त्रिदशपति मुकुटभासुर चूडामणि रश्मिरज्जितारुणचरणः। जय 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 त्रैलोक्यकाण्डशोभिशिखामणे नुत् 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 स्वान्तध्वान्तं जगत्कमलार्कना। नय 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 स्वामिन् शान्तिं नितान्तमनन्ति माम। नय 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 त्रातालोकैकमित्रभवता परा। चित्ते मुखे शिरसि पाणिपयोजयुग्मे भक्तिं स्तुतिं विनतिमज्जलिमज्जसेव चक्रियते चरिकरीति चरिकरीति यश्चरकरीति तव देव धन्या। जन्मोमार्जं भवतु भवता पादपद्मं न लभ्यं तच्चेत् स्वैरं चरतु न च दुर्दैवतां सेवतां सा। अश्नात्यन्नं यदि सुलभं दुर्लभं चेन्मुदास्ते क्षुद्वैयावृत्यै कवलति कः कालकूटं बुभुक्षु। रूपं ते निरुपाधिसुन्दरमिदं पश्यन् सहस्रेक्षणा प्रेक्षा कौतुककारिकोऽत्र भगवन् नौपेतवस्थान्तरं। वाणीं गद्गदयन् वपुः पुलकयन् नेत्राद्वयं श्रावयन् मूर्धानं नमयन् करौ मुकुलयन् चेतोऽपि निर्वापयन्। त्रस्तारातिरितीतकालविदिति त्राता त्रैलोक्या इति श्रेया सुतिरिति श्रियां निधिरिति श्रेष्ठासुराणामिति। प्राप्तोऽहं शरणं शरणमगते त्वां तत्यजोपेक्षणं रक्ष क्षेमपदं प्रसीद जिन किं विज्ञापिते गोपितै। त्रैलोक्यराजेन्द्र किरीटकोटि प्रभाविरालीडपदारविन्दं निर्मूलमुन्मूलितकर्मवृक्षं जिनेन्द्रचन्द्रं प्रणमामि भक्त्या। करचरणतनुविघाता ददतो निहिता प्रमादतः प्राणी ईर्यापत्मिति भित्त्या मुच्छे तद्दोषहान्यर्थम् ईर्यापथे प्रचरताद्य मया प्रमादा देकेन्द्रिय प्रमुख जीवनिकाय बाधा। निर्वर्तिता यदि भवेदयुगान्तरेक्षा मिथ्या तदस्तु दुरितं गुरुभक्तितो मे। परिक्रमा विभन्ते इरियावय्याय विराणाय अणगुत्ते ऐगमणे ऋगमणे थाणेगमणे चक्कमणे पाणुगमणे बिजुगमणे हरिदुगमणे उच्चापस्वन खेसियाण बीडिये पैठावड़ियाँ जे जीवा एंदियावा बेंदियावा तेंदियावा चौरिंदियावा पंचिंदियावा डोलिदावा पिंडिदावा संगठिदावा संघादिदावा उद्दाविदावा परिदाविदावा कृच्छिदावा लिस्सिदावा छिंजिदावा भिंदिदावा थाणदोवा थाणचकमर्दोवा तस उत्तरगणं तस पायच्छित्कर्णं तस विसोहीकर्णं जावहरन्ताणं भयवन्ताणं नमोक्कारं पज्जुवासं करीमि तावकालं पापकम्मं दुश्चर्यं भोस्रामि। ॐ नमो हरिन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वज्झायाणं नमो लोये संसाहुणं। ॐ नमो परमात्मने नमो नेकान्ताय शान्तये इच्छामि भन्ते आलोचेयुं इर्यावयस्य पूर्वोत्तर दक्षिण पश्चिम चौदिषु विदिशासु विहरमाणेन जुगन्तं टिट्ठणा भव्येन टट्ठवा पमाटोसेन डबडबचर्याय पाठभूतजीवसत्ताणम् एदेशिम् उपघादो कदो वा कारिदो वा किरन्तो वा समृमणिदो तस्मिच्छामि दुक्कडम्। पापिष्टेन दुरात्मना जडदिया मायाविना लोभिना रागद्वेषमलीमसेन मनसा दुष्कर्मयन् निर्मितं त्रैलोक्याधिपते जिनेन्द्र भवता श्रीपादमूलेऽधुना निन्दापूर्वमहं जहामि सततं निर्वर्त्ये कर्मणा। जिनेन्द्रमुन्मूलितकर्मबन्धं प्रणम्य सन्मार्गकृतस्वरूपम् अनन्तबोधादिभवं गुणौघं क्रियाकलापं प्रकटं प्रवक्ष्ये। इति श्री अर्हद्भक्ति समाप्तम्।